हरिः ओम्। ॐ गणानां त्वा गणपतिगुं हवामहे कविं कवीनाम् उपमश्रवस्तमं ज्येष्ठराजं ब्रह्मणाम् ब्रह्मणस्पतः न शृण्वन्नोतिभिः सीदसादनम् प्रणो देवी सरस्वती वाचेभिर्वाजिनीवती धीनामभित्रयवतु गणेशाय नमः सरस्वत्यै नमः श्रीगुरुभ्यो नमः हरिः ओम्। सहस्रशीरुषा पुरुषः सहस्राच्च सहस्रपात् स भूमिं विश्वतो भृत्वा अत्यतिष्ठद्दशाङ्गुलम् पुरुष एवेदगुं सर्वम् यद्भूतं यच्च भव्यम् उदामृतत्वस्येषानः यदन्नेनातिरोहति एतावाणस्य महिमा अथोऽध्यायागुश्च पूरुषः आदोहोऽस्य विश्वाभूतानि कृपादर्श्याममृतम् दिवे कृपादूर्थोदयेत् पुरुषः आदोऽस्य हेहाद्भवात् पुनः ततो विश्वं विक्रामत् शासनानशनेऽभि तस्मात् विराडजायत विराजोऽधिपूरुषः सजातो अत्यरिश्चद पश्चात् भूमिमधो पुरः यत्पुरुषेण हविषा देवा यज्ञवदन्वदः असन्तो अस्यासेधाज्यम् ग्रेष्महित्मः सरद्दविः सप्तास्यासन् परितयः त्रिसप्तः समिदकृताः देवायत्यघ्यन्तन्भानाः अभत्नन् पुरुषं वशुम् तैयज्ञम् बर्हिषे प्रोक्षन् पुरुषम् जातमकृतः तेन देवा अयजन्त साध्या ऋषयश्च ये तस्मात् यज्ञात् सर्वहुदा संवृतम् प्रषधाध्यम् अशोकस्ताकश्चक्रे वायव्यान् आरण्यान् ग्राम्यांश्च ये तस्मात् यज्ञात् सर्वहुदा सामानि जग्झिरे छन्दागुंसि जग्झिरे तस्मात् यथस्तस्मानजायत तस्मादश्वा अजायन्त एकेचोभयादतः गावोह जग्झिरे तस्मात् तस्माज्जाता अजावयः यत्पुरुषम् व्यततुः कथिता व्यकल्पयन् मुखम् किमस्य कौ बाहु का भूरूपादा उच्चयत् ब्राह्मणोऽस्य मुखमासीत् बाहुराजन्यकृतः ओरोदस्य त्वैश्चः पभ्यागुम् शूद्रो अजायत चन्द्रमा मनसो जातः चक्षोः सूर्यो अजायत मखादीन्द्रस्याग्निश्च प्राणाद्वायुरजायत नाभ्यामासिदन्तरिक्षम् शेष्णोऽध्यौ समवर्तत अभ्याम् भूमिर्दिशस्तोत्रात् तथा लोकागुम् अकल्पयन् वेदाहमेतम् पुरुषम् महान्तम् आदित्यवर्णम् तमसस्तु पारे सर्वाणि रूपाणि विचित्य धीरः नामानि कृत्वा विबधनि यदास्थे धाता पुरस्ताद्यमुदा जहार शक्रप्रविद्वान् प्रतिशश्चतस्रजः त्वमेवम् विद्वान्नमृत ह्य भवति नान्यः पन्था अयनाय विद्यते यज्ञेन यज्ञमयजन्त देवाः तानि धर्माणि प्रथमान्यासन् देहनाकम् महिमानस्य चन्ते यत्र पूर्वे साध्या सन्ति देवाः अभ्यः सम्बोध पृथिव्यैरथ आच्छ विश्वकर्मणः समवर्ततादि तस्य त्वष्टापित तद्रूपमेदे तत्पुरुषस्य विश्वमाजानमग्रे एधाहमेतम् पुरुषम् महान्तम् आदित्यवर्णम् तमसः परस्तात् त्वमेवम् विद्वान्नमृत इह भवते अन्यः पन्था विद्यते यनाय प्रजापतिः शर्तिगर्भेऽन्तः अजायमानो बहुधा
बहुधा विजायते तस्य देहा परिजानन्ति योनिम् परेर्च्छेनाम् पदमिच्छन्ति भेदसः यो देवेभ्यः दपति यो देवानाम् पुरोहितः पूर्वो यो देवेभ्यो जातः नमो रुचाय ब्राह्मये रुचं ब्राह्मम् जनयन्तः देवा अग्रे तदब्रुवन् यस्त्वैवम् ब्राह्मणो विद्यात् तस्य देव असन्वते लक्ष्मेश्च वत्योः अहोरात्रे पार्श्वे नक्षत्राणि रूपम् अश्विनौ व्याप्तम् इष्टम् मनिषाणाम् अमुम् मनिषाणाम् सर्वम् मनिषाणाम् ॐ तच्छय्योरावृणीमहे दातुम् यज्ञाय दातुम् यज्ञपतये दैवीः स्वस्य नः स्वस्तिर्मानुषेभ्यः ऊर्ध्वम् जगातु मेढसम् अन्नोऽस्तु धिपते चतुष्पदे ॐ शान्ति शान्ति शान्तिः सहस्रशीर्षम् देवम् विश्वाक्षम् विश्वशम्भुवम् विश्वम् नारायणम् देवमक्षरम् परमम् पदम् विश्वतः परमान् नित्यम् विश्वम् नारायणम् हरिम् विश्वमेवेदम् पुरुषस्तद्विश्वमधीमते अधिम् विश्वस्यात्मेश्वरम् चात्मदम् शिवमच्युतम् नारायणम् महात्मेयम् विश्वात्मानम् परायणम् नारायणपरो ज्योतिरात्मा नारायणः परः नारायणपरोऽध्याता ध्यानम् नारायणः परः यस्य किञ्चित् जगत् सर्वम् दृश्यते श्रूयते वा अन्तर्बहिश्च तत्सर्वम् व्याप्य नारायणस्थितः अनन्तमव्ययम् कविकुम् समुद्रान्तम् विश्वशम्भुवम् पद्मकोशप्रदेकाशकम् हृदयम् चाप्यधोमुखम् अथो निश्चाविदस्यान्तेनाभ्यामुपरितिष्ठते कालमालापनम् भाति विश्वस्यायतनम् वहते सन्ततम् शिलाभिस्तुलम् भक्त्याघोषसन्निभम् तस्यान्ते सुशिरकम् सूक्ष्मम् तस्मिन् सर्वम् प्रतिष्ठितम् तस्य मध्ये महारग्निर्विश्वार्चिर्विश्वतोमुखः तोग्रमप्रवचन्तिष्ठन्नहारभजनः कविः तिर्यगोर्धमदस्याही रश्मयस्तस्य सन्तता सन्धावयतुष्वम् देहमापादतलमस्तकः तस्य मध्ये मन्यशिखा अन्योर्ध्वावस्थितः एततोयतमध्यस्था विद्युल्लेखे भवाश्वरः एवारशोकवत्कन्वे भेदाभास्वत्करूपमा तस्या शिखाया मध्ये परमात्मा व्यवस्थितः स ब्रह्म स शिव स हरिश्चेन्द्र प्रोक्षरः परमश्वरान् मृतकम् सत्यम् परम् ब्रह्म पुरुषम् कृष्णमङ्गलम् ऊर्ध्वरेतम् विरूपाक्षम् विश्वरूपाय वै नमो नमः नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुः प्रचोदयात् ॐ सहना भवतु सहनो भुनक्तु सह वीर्यम् करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै ॐ शान्ति शान्ति शान्तिः यदक्षरपदभ्रष्टम् मात्राहीनम् त्वयद्भवेत् तत्सर्वम् क्षम्यताम् देवनारायणि नमोऽस्तुते यशर्गबिन्दुमात्राणि पदपादाक्षराणि च भवनानि चातिरिक्तानि समस्वसाईश्वरः अपराधसहस्राणि क्रियन्ते हर्निशम् मयः दासोऽयमिति वा मत्वा समस्वसाईश्वरः अन्यथा शरणम् नास्ति त्वमेव शरणम् मम तस्मात् कारुण्यभावेन रक्षसाईश्वरः हरिः ॐ दत्तत्रे साईश्वरार्पणमस्तु श्रीगुरुभ्यो नमः हरिः ॐ
साई भवानी
माधव गोपाल केशव समस्तलोका भवन्तु समस्तलोका सुखिनो भवन्तु समस्तलोका सुखिनो भवन्तु ॐ शान्ति शान्ति शान्ति। जय बोलो भगवान श्री सत्य साई बाबा जी की।